वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ॐ अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ॐ अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ॐ अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ॐ
प्रथमचरित sorry. ॐ प्रथमोऽध्यायः प्रथमचरित्र sorry. ॐ प्रथमो ध्यायः sorry. Where Saranji? प्रथमोऽध्यायः ॐ प्रथमोऽध्यायः. I'm not seeing it on the screen. Sorry, that's why. Okay, you come back home and then do it. No, I've stopped now. I'm ready to do it. I just don't see that line. ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रस्य जपे विनियोगः. Chant slowly. You don't have to be in urgency. Yes, sir. Dhyanam. Yeah. I had a doubt. In some places we have in the earlier in the Kilakam and all we had Mahakali Prityarthe or Pritaye or Prityartham, all these All different same. ones. Same. It's all the same. Can we uniform them or something? It's okay. Whatever it is there, we do it the same only. There is Okay. no uniformity not required. So it's same. It's all meaning same. Yeah. What's the doubt? My doubt is in some places we say Gayatri Chandah. Okay, then leave it. Sandhi is, we have not seen that. Okay. I know what you are asking. Yeah. Dhyanam. Om Khadgam Chakragadeshu Chapaparigham Cholam Bushundim Shiraha. ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघाञ्छूलं भुशुण्डीं शिरः. ॐ खड्गं चक्रगदेषु चापपरिघाञ्छूलं पुशुण्डीं शिरः. ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डी शिरः. ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघाञ्छूलं भुशुण्डीं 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 शिरः. शङ्खं सन्धदतीं करैस्तृणयनां सर्वाङ्गभूषावृताम्. शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम्. शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम्. Shankham, not Sangam. शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम्. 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 ॐ खड्गं चक्रगदेषु चापपरिघाञ्छूलं भुशुण्डीं शिरः. शङ्खं सन्धदतीं करैस्तृणयनां सर्वाङ्गभूषावृताम्. ॐ खड्गं चक्रगदेषु चापपरिघाञ्छूलं भुशुण्डीं शिरः.
शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् ॐ खड्गं चक्रगतेषु चापपरिघान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् ध्यानम् खड्गं चक्रगदेषु चापपरिघान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् ध्यानम् Oh, sorry. ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् ॐ खड्गं चक्रगदेषु चापपरिगान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् ॐ खड्गं चक्रगदेषु चापपरिगान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् नीलाश्मद्युतिमहस्य पाददशकां सेवे महाकालिकाम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् यामस्तौत्स्वभविते हरौ कमल स्वपिते not स्वभविते स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् यामस्तौत्स्वपिते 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 हरौ कमलजो हन्तुं मधुं कैटभम् ध्यानम् ॐ खड्गम् okay sorry this is two lines नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्
नीलास्मद्युतिमा मास्य पाददशकां सेवे महाकालिकां व्यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् sorry. नीलाश्मद्युतिमहास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरो कमलजो हन्तुं मधुं कैटभम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघाञ्चूलं भुषुण्डीं शिरः शङ्खं सन्धदतीं करैस्तृणयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयना सर्वाङ्गभूषावृता सन्धदतीम् शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ खड्गं चक्रगतेषु चापपरिघाञ्चूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ध्यानम् खड्गं चक्रगदेषु चापपरिघान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमहास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघाञ्चूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्त्वौ त्वपिते हरो कमलजो हन्तुं मधुं कैटभम् ध्यानम् ॐ
खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिसूर्यतनयो यो मनुः कथ्यतेष्टमः. Or we can do one line completely also. If you are okay, we can do also. You want to split or wait? We'll split the first time, Sharanji. सावर्णिसूर्यतनयः यो मनुः कथ्यतेष्टमः. ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयः. Should I complete the line, Sharanji? यो मनुः कथ्यतेष्टमः. Yes. Oh, then we'll do full line. सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः. ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः। ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सर्वाणि सूर्यतनयो यो सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः। ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः। ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णि सूर्यतनयो यो मनुः कथ्यतेष्टमः। ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः। ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः। निशामयतदुत्पत्तिं विस्तराद्गततो मम. निशामयतदुत्पत्तिं विस्ताराद्गदतो मम. विस्तराद्गततो मम. विस्तराद्गदतो मम. निशामयतदुत्पत्तिं विस्तराद्गदतो मम। Sorry? Mama, not mamaha. No, mama only. Yes, mama. निशामयतदुत्पत्तिं विस्तराद्गदतो मम। निशामयतदुत्पत्तिं विस्तराद्गदतो मम। निशामयतदुत्पत्तिं विस्तराद्गततो मम। निशामयतदुत्पत्तिं विस्तराद्गदतो मम।
निशामय तदुत्पत्तिं विस्तराद् गदतो मम सावर्णिः सूर्यतनयो यो मनुक्षत्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गदतो मम सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमा निशामय त्यतेष्टमः सारी सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः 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 स बभूव महाभागः सावर्णिस्तनयोरवेः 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 महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सर्वाणि स्तनयोरवेः सावर्णिस् न सवर्णि सावर्णिस्तनयोरवेः महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः
महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णस्तनयोरवेः महामायानुभावेन यथा मन्वन्तरादिपः स बभूव महाभागस्सावर्णिस्तनयोरवेः महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः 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 सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले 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 स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः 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 सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् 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 तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान्
तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः होला विध्वंसिनस्तदा बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा बभूवुः शत्रवो भूपाः कोला विध्वंसि नस्तधा बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा बभूवुः शत्रुवो भूपाः कोला विध्वंसिनस्तदा बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य पालयतः सम्यक् प्रजापुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा Stop here. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर प्रसीद परमेश्वरी ॐ तत्सत् सर्वं ब्रह्मार्पणमस्तु धन्यवादः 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 शरण्जी। धन्यवादः शरणजी। धन्यवादः शरण्जी।